अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। झारखण्डे आन्दोलनरतैः छात्रैः ऑगस्ट मासस्य 20तमे दिनाङ्के मुख्यमन्त्री आवासावरणपरा सञ्चेतना अस्ति प्रकाशिता। तत्र आन्दोलनरत छात्रेभ्यः राज्यप्रशासनपक्षतः संवादार्थमाप्तमस्ति तावत् निमन्त्रणम्। अद्य अपराह्णे छात्रप्रतिनिधिभिः सह पक्षद्वयीयः संवादः सम्भाव्यमानः। श्रीराम मंदिर धन समर्पण संबद्धं भ्रष्टाचार प्रकरणम् आलक्ष्य उच्चतमन्यायालये स्यात् वादश्रवणम् अद्य। उच्चतमन्यायालयस्य अवधाने विशेषान्वीक्षणदलेन भवेदन्वीक्षणम् इत्येतद् लक्ष्यान्वितासु याचिकासु भवेत् वादश्रवणम्। उत्तर पश्चिम दिग्वर्तिन्याः वंगखात्याः उपरि न्यूनापीड प्रभावात् ओडिशा पश्चिम बंगाल छत्तीसगढ़ झारखंड राज्येषु प्रभूततः प्रभूततरायाः अतिवृष्टेः सञ्चेतना अस्ति ख्यापिता। ओडिशा राज्ये तावत् जलौघ संकटं प्रवर्तमानमेव। संयुक्त राज्य अमेरिका दक्षिण कोरिया देशयोः मध्ये ईरान विषयमाश्रित्य संघर्षस्थितिः उत्पन्ना। ईरान देशविरुद्धं सैन्यकार्यजातमालक्ष्य सहभागितायाः स्वीकरणं स्वकं ख्यापितं दक्षिण कोरिया देशेन। संयुक्त राज्य अमेरिकीयः राष्ट्रपति ट्रम्प इत्यसौ तावत् दक्षिण कोरिया देशेन सह संयुक्त सैन्याभ्यासानां न्यूनीकरणाय पेण्टागन् इत्येतत् विनिर्दिष्टवान्। वर्ल्ड बैडमिंटन चैंपियनशिप इत्येषा प्रतियोगिता अद्य प्रभृति आरभते। पीवी सिन्धु सात्विक चिराग युगलं च भारतीयम् आह्वानं प्रस्तोतुं सर्वथा सज्जे। 17 वर्षाणाम् अनन्तरं तावत् भारतं पुनरपि एतस्याः प्रतिष्ठितायाः प्रतियोगितायाः आतिथेयमस्ति सम्पाद्यमानम्। अद्य अस्ति नागपञ्चमी अथ श्रावणमासस्य तृतीयः सोमवासरः अपि। प्रातःकालादेव शिवालयेषु श्रद्धालूनां महती संख्या अस्ति अवलोक्यमाना। साम्प्रतं वार्ताः विस्तृतीकृताः। झारखण्ड राज्ये सततम् आन्दोलनरताः सन्ति छात्राः। झारखण्डे आन्दोलनरतैः एतैः छात्रैः ऑगस्ट मासस्य 20तमे दिनाङ्के मुख्यमन्त्री आवासावरणपरा सञ्चेतना अपि पूर्वतः प्रकाशिता अस्ति। तत्र आन्दोलनरत छात्रेभ्यः साम्प्रतं तावत् राज्यप्रशासनपक्षतः संवादार्थं निमन्त्रणम् आप्तमस्ति। एतन्निमन्त्रणानुगुणम् अद्य अपराह्णे छात्रप्रतिनिधिभिः सह पक्षद्वयीयः सम्भाव्यमानः अस्ति इति अवधातव्यतथ्यम्। उच्चतमन्यायालये श्रीराम मंदिर धन समर्पण संबद्धं भ्रष्टाचार प्रकरणम् आलक्ष्य अद्य वादश्रवणं भवेत्। वस्तुतः अद्यतने वादश्रवणे उच्चतमन्यायालयस्य अवधाने श्रीराम मंदिर धन समर्पण संबद्धं भ्रष्टाचार प्रकरणम् अभिलक्ष्य विशेषान्वीक्षणदलेन अन्वीक्षणं भवेत् इत्येतद् लक्ष्यान्वितासु याचिकासु विचारः तदनुगुणं निर्णयः च ख्यापितो स्याताम् इति सम्भाव्यते। पूर्व प्रधानमन्त्रिणः अथ भारतरत्न विभूषितस्य अटल बिहारी वाजपेयी वर्यस्य पुण्यतिथ्यवसरे देशस्य अनेकेषु स्थलेषु श्रद्धाञ्जलिकार्यक्रमाः ह्यः समायोजिताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या, उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अथ प्रधानमन्त्री नरेन्द्र मोदी नवदिल्लीस्थिते तदीये स्मारके सदैव अटल इत्यत्र सम्प्राप्य तस्मै पुष्पाञ्जलिम् अर्पितवन्तः। एतस्मिन् अवसरे पूर्वराष्ट्रपतिः रामनाथ कोविन्दः, राज्यसभायाः उपसभापतिः हरिवंशः, लोकसभाध्यक्षः ओम बिरलाः, केन्द्रीय मंत्री राजनाथ सिंहः, दिल्ल्यां मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ भाजपेति दलस्य च राष्ट्रीय अध्यक्षः नितिन नवीनः च उपस्थिताः आसन्। पश्चिम बंगाल राज्ये ह्यः प्रभृते आयुष्मान भारत इत्याख्या स्वास्थ्यागोपयोजना प्रवर्तिता जाता। राज्य प्रशासनस्य अनुसारेण 39 लक्षाधिक त्रिकोटि संख्याकाः जनाः एतया योजनया लाभान्विताः भवेयुः।
पात्रपरिवारेभ्यः प्रतिवर्षं 5 लक्षरूप्यकमिता धनव्यवहाररहिता स्वास्थ्यागोपसुविधा तत्र प्रदास्यते। योजनायाः अन्तर्गतं राज्यस्य 30,900-संख्याकाः चिकित्सालयाः सम्मिलिताः सन्ति, येषु 3,100-संख्याकाः नैजचिकित्सालयाः, 27,600-संख्याकाः च प्राशासनिकचिकित्सालयाः सन्ति। लाभार्थिनः आयुष्मान् इति पत्रकेण चिकित्सालयेषु सुविधाम् आप्तुं शक्ष्यन्ति। येषां पार्श्वे आयुष्मान् इति पत्रकं न स्यात् ते चिकित्सालये एव स्वपात्रतां प्रस्तूय पञ्जीकरणं कारयितुं शक्नुयुः। तावदारम्भे एषा योजना स्वास्थ्यसाथी, मुख्यमंत्री स्वास्थ्य बीमा योजना इत्येताभ्यां सह प्रवर्तेत। मासत्रयस्य समीक्षायाः अनन्तरं स्वास्थ्यसाथी इत्याख्या योजना प्रशासनेन शनैः समापयिष्यते। ध्यातव्यमस्ति यत् योजनायै एतस्यै केन्द्रप्रशासनेन प्रायः 1,000 कोटि रूप्यकाणि तावत् आवंटितानि सन्ति। एतस्यां योजनायां प्रतिशतं 60 व्ययं केन्द्रप्रशासनं, प्रतिशतं 40 मितं च व्ययं राज्यप्रशासनं निर्वक्षतः। प्रशासनेन सबलं प्रतिज्ञावचनं प्रकाशितं यत् कश्चिदपि पात्रत्वं भजमानः जनः एतस्याः योजनायाः लाभेन कथमपि वञ्चितः न भविष्यति इति। दिल्ली मेट्रो परिचालनेन नियतायाः सामयिकतायाः विश्वसनीयतायाः च निकषयोः हांगकांग मेट्रो, पेरिस मेट्रो, न्यूयॉर्क सबवे इत्येतानि जगतः सुप्रतिष्ठितानि मेट्रो परिचालनानि पृष्ठीकृत्य प्रकृष्टा उपलब्धिः समधिगता अस्ति। एतस्मिन् वर्षे डेल्ही मेट्रो रेल कॉर्पोरेशन इत्येतेन प्रतिशतं प्रायः 100-मितायाः एव नियतायाः सामयिकतायाः अङ्कनं विधाय जगतः सुप्रतिष्ठितानि मेट्रो परिचालनानि पृष्ठीकृतानि। अत्र अवधातव्यं तथ्यमस्ति यत् दिल्ली मेट्रो परिचालनानुसारेण 1 मिनिट् इत्यतः न्यूनः समयः अपि विलम्बत्वेन मनुते। 23 वर्षेभ्यः पूर्वं प्रायः 1.5 किलोमीटर परिमितदौर्येण सह एव 6 स्थानकेभ्यः दिल्ली मेट्रो परिचालनम् आरब्धमासीत्। साम्प्रतं तावत् 16,400 किलोमीटर दौर्यसमन्वितं दिल्ली मेट्रो परिचालनं 3,300 स्थानकानि यावत् सम्प्राप्यमाणमस्ति। यात्रिकाणां सततं वर्धमानां संख्याम् अथ प्रवृद्धपरिपथानाम् आपीडम् अभिलक्ष्य अपि दिल्ली मेट्रो परिचालनं स्वदक्षतां विश्वसनीयतां च सम्पादितवदस्ति। सम्प्रति विना चालकं मेट्रो परिचालनं प्रतिशतं 29 मितं जातमस्ति। आहत्य सुनिश्चितसमयगतपरिचालनेन सह यथायुगं प्रविधिदाक्ष्यम् अत्र सम्प्रयुज्यमानमस्ति। एवं डेल्ही मेट्रो रेल कॉर्पोरेशन इत्येतेन वैश्विकस्तरे स्वीया उत्कृष्टता विशेषतः प्रदर्श्यमाना अस्ति इति विशिष्टं हि तथ्यम्। दिल्ल्याः हृत्स्थले अवस्थितं राष्ट्रपतिभवनस्य अमृतोद्यानं पुनरपि साधारणजनेभ्यः समुद्घाटितमस्ति। एतस्मिन् क्रमे अमृतोद्यानं वार्षिकं ग्रीष्मकालिकं संस्करणं केवलं पुष्पाणि यावत् सीमितं नास्ति, प्रत्युत देशस्य समृद्ध स्वदेशस्तरीयं पुष्पवैविध्यमपि अत्र द्रष्टुं शक्यम्। प्रायः 15 प्रहलमिते विस्तृते रम्ये उद्याने एतस्मिन् क्रमे प्रावृट्सत्रियाणि देशजपुष्पाणि आकर्षणकेन्द्राणि सन्ति। वार्षिक ग्रीष्मकालिक संस्करणस्य अन्तर्गतम् अमृतोद्यानम् ऑगस्ट मासस्य 16 दिनाङ्कतः नाम ह्यः प्रभृति सेप्टेम्बर मासस्य 15 दिनाङ्कं यावत् समुद्घाटितं स्यात्। ध्यातव्यमस्ति यत् अमृतोद्याने प्रवेशार्थं शुल्कप्रदानं कथमपि स्वीकृतं नास्ति, परं तत्र प्रवेशस्य किं वा आगमनसमयस्य सुनिश्चयनाय अध्यन्तर्जालप्रक्रिया समाश्रयणीया अस्ति एव। साधारणजनेभ्यः यथापूर्वं सुविदितमेव यत् उद्यानविशेषः एषः प्रातःकालिकात् 10 वादनात् आरभ्य सायं 6 वादनं यावत् उद्घटितः भवति इति। यत्र सायं 5 वादनात् पश्चात् प्रवेशः न दीयते, अथ सोमवासरे उद्यानस्य एतस्य पिधानं च भवति। वस्तुतः राजधानीं नवदिल्लीं प्रति आगन्तारः ये तेभ्यः अथ विशिष्य दिल्लीवासिभ्यः अमृतोद्यानं न भ्रमणस्थलमात्रम् अपितु एतद् राष्ट्रपतिभवनपरिसरीयसौन्दर्यस्य भारतस्य देशजपुष्पाणां रिक्थस्य समीपतः दर्शनाय अपि विशिष्टस्थलत्वेन राजमानमस्ति इति। पेट्रोल इत्येतस्मिन् तैलेन्धने इथेनॉल इत्येतस्य इन्धनस्य मिश्रणम् आलक्ष्य एषु दिवसेषु सामाजिकान्तर्जालपटलेषु सततं मिथ्याप्रचारः क्रियमाणः अस्ति। एतस्मिन्नेव प्रकरणे प्राकृतिकेन्धनमन्त्रालयेन अनतिचिरमेव स्पष्टीकरणम् अपि प्रदत्तम्। प्रशासनेन उक्तमस्ति यत् इथेनॉल इत्येतेन इन्धनेन मिश्रितस्य शिलातैलस्य विषये ये आग्रहाः जायमानाः सन्ति ते वैज्ञानिकप्रमाणेभ्यः सर्वथा पृथग्भूताः सन्तिष्ठन्ते इति।
प्रशासनेन स्पष्टीकृतं यत् E20 पेट्रोल इति तैलीन्धनस्य क्रियान्वयनात् पूर्वं वाहननिर्मातृभिः प्रविधिसंस्थानैः विशेषसंस्थाभिः सह व्यापकपरीक्षणं जातमस्ति। मन्त्रालयप्रदत्तवक्तव्यानुसारं E15 इत्येतत् मिश्रितं पेट्रोल इति तैलीन्धनं विगत सार्धत्रिवर्षेभ्यः अथ च E19 E20 इत्येतत् मिश्रितं पेट्रोल तैलीन्धनं विगत सार्धद्विवर्षतः उपयुज्यमानमस्ति। यदि E20 इत्येतेन पेट्रोल तैलीन्धनेन वाहनेषु दुष्प्रभावः अभविष्यत् तर्हि कोटिसंख्याकेषु वाहनेषु समस्याः, उपभोक्तॄणाम् आक्षेपाः अथ च समवायानां संशोधनाभियानानि अभविष्यन्निति। सद्यैव भारतीय रेल विभागेन हरितोर्जा क्षेत्रे महत्वपूर्णः उपक्रमः समारब्धः। उत्तरमध्यवर्ती रेलगतेन प्रयागराजमण्डलेन प्रथमवारं रेलयानस्य एकस्य कक्षस्य छदौ 7 किलोवाट् क्षमतायुतः सूर्योर्जासंयन्त्रस्य स्थापना कृता अस्ति। एतेन नवाचारेण रेलकक्षेषु साक्षात् विद्युत् प्रवाहः उपलब्धः स्यात्, येन व्यजनानि, ऊर्जापूरकाणि, यन्त्रान्तरादीनि च सञ्चालयितुं पारम्परिकविद्युतः आवश्यकता न्यूना भविष्यति। एतेन हि रेलकक्षगताः सर्वाः अपि विद्युत् सुविधाः सौरोर्जसा सञ्चालितानि स्युः। रेलविभागानुसारं प्रतिवर्षम् एतेन प्रायः 13,500 यूनिट् मितायाः विद्युतः संरक्षणं जायेत अथ च 11 टन्मितं कार्बन् पदार्थोत्सर्जनमपि न्यूनं भवेत्। वस्तुतः एषः 500 वृक्षाणां रक्षणतुल्यः पर्यावरणसंरक्षणप्रकल्पः स्वीक्रियमाणः अस्ति। उत्तर-पश्चिमदिग्वर्तिन्याः वङ्गखात्याः उपरि न्यूनापीडप्रभावात् ओडिशा, पश्चिमबङ्गाल, छत्तीसगढ़, झारखण्ड राज्येषु प्रभूततरायाः अतिवृष्टेः सञ्चेतना ख्यापिता अस्ति। ओडिशा राज्ये तावत् साम्प्रतमपि जलौघसङ्कटं प्रवर्तमानमेव। संयुक्त राज्य अमेरिका दक्षिण कोरिया देशयोः मध्ये ईरान विषयमाश्रित्य संघर्षस्थितिः उत्पन्ना अस्ति। ईरान देशविरुद्धं सैन्यकार्यजातमालक्ष्य सहभागितायाः स्वीकरणं स्वकं ख्यापितं तावत् दक्षिण कोरिया देशेन। संयुक्त राज्य अमेरिकीयः राष्ट्रपतिः ट्रम्प इत्यसौ दक्षिण कोरिया देशेन सह संयुक्त सैन्याभ्यासानां न्यूनीकरणाय पेण्टागन् इत्येतत् साक्षात् विनिर्दिष्टवान् अस्ति। वर्ल्ड बैडमिंटन चैंपियनशिप इत्येषा प्रतियोगिता अद्य प्रभृति आरभते। PV सिन्धु, सात्विकचिराग युगलं च भारतीयम् आह्वानं प्रस्तुतुं सर्वथा सज्जे स्तः। 17 वर्षाणाम् अनन्तरं भारतं पुनरपि एतस्याः प्रतिष्ठितायाः प्रतियोगितायाः आतिथेयमस्ति सम्पाद्यमानम् इति क्रीडाप्रेमिभिः अवज्ञेयम्। अद्य नागपञ्चमी अथ श्रावणमासस्य तृतीयः सोमवासरः च। प्रातःकालादेव शिवालयेषु श्रद्धालूनां महती संख्या अवलोक्यमाना अस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।